हरिः ओं विघ्नेश्वराय नमः। श्रीमद्देवी भागवत महात्म्यंतर्गत अथ पंचमो अध्यायः। ऋषय उचुः श्रोत महाभाग श्रुतं महात्म्यमुत्तमम् अधुना श्रोतुमिच्छामः पुराणश्रवणे विधिं। श्रोत उवाच श्रूयतां मुनयः सर्वे पुराणश्रवणे विधिं। नराणां शृण्वतं येन सिद्धिः स्यात् सार्वकामिकी। आदौ दैवज्ञमाहूय मुहूर्तं कल्पयेत् सुधिः। आरभ्य शुचिमासं तु मासखटकं शुभावहं। हस्तास्वी मूला पुष्यर्क्षि ब्रह्म मैत्रेन्दुविष्णवे। सत्यथौ शुभभरे च पुराणश्रवणं शुभं। गुरो भाद्वे दवेदाब्ज सराङ्गाब्धिगुणैः क्रमात्। धर्माप्ति रिन्धेरा प्राप्तिः कथा सिद्धिः परं सुखं। पीडाथ भूपति भयं ज्ञानप्राप्तिः क्रमात् फलं। पुराणश्रवणे चक्रं शोधये शिवभासितम्। अथवा प्रीतये देव्या नवरात्रा चतुष्टये। शृणुयाद्धन्यमासेऽपि तिथिवारच्छशोधिते। सम्भारं तादृशं कार्यं विवाहादौ च यादृशं। नवाहयज्ये चाप्यस्मिन् विधेयं यत्नतोधिः। सहायावहवः कार्य दम्भलोभविवर्जितः। चतुराश्च वधान्याश्च देवी भक्तिपरा नराः। प्रेष्या यत्नेन वार्तिह्यं देशे देशे जने जने। आगन्तव्यमिहावश्यं कथा देव्या भविष्यति। सौराश्च गणपत्याश्च शैवाः शाक्ताश्च वैष्णवाः। सर्वेषामपि सेव्येयं यतो देवाः सशक्तयः। श्रीमद्देवी भागवत पीयूषरसलोलुपैः। आगन्तव्यं विशेषेण कथार्थं प्रेम तत्परैः। ब्राह्मणाद्याश्च ये वरुणः स्त्रियश्च श्रमणस्तथा। सकामाश्चापि निष्कामः आदव्यं तैः कथामृतं। नावकाशः कदाचित् स्यान्नभाः श्रवणेऽपि तैः। आगन्तव्यं सतः कालं यज्ञैः पुण्यक्षणस्थितिः। विनयेनैव कर्तव्यमेवोक्माकारुणं नृणाम्। आगतानां च कर्तव्यं वासस्थानं यथोचितं। कथास्थानं प्रकर्तव्यं भूमौ मार्जनपूर्वकं। लेपनं गोमयेनाथ विशालायां मनोरमं। कारयस्तु मण्डपो रम्यौ रम्भास्तम्भोपशोभितः। वितानमुपरिष्ठात्तु पताकाध्वजराजितः। वक्तोश्चैवासनं दिव्यं सुखास्तरणसंयुतं। रचितव्यं प्रयत्नेन प्राङ्गमुखं वाप्योद्धङ्गमुखं। यथोचितानि कुर्वीत श्रोतॄणामासनानि च। नृणां चैवाथ नारीणां कथाश्रवण हेतवे। वाग्मी दान्तश्च शास्त्रज्ञौ देव्याराधन ततपरः। दयालुर्निःस्पृहो दक्षो धीरो वक्तोत्तमो मतः।
ब्रह्मणो देवता भक्तः कथारसपरायणः उदारो लोलुपो नम्रः श्रोता हिंसादिवर्जितः पाखण्डनिरतो लुब्धः स्त्रैणो धर्मध्वजस्तथा निष्ठुरः क्रोधनुः वक्ता देवी यज्ञेन सस्यते संशयक्षेदनायैकः पण्डितश्च तथा गुणः श्रोत्रे बोधकृतव्यग्रः कार्यवक्तुः सहायकृत् मुहूर्तदिवसाद्धरवाग्वक्त्रे श्रोत्रादिभिर्जनैः कर्तव्यं क्षौरकरमादि ततो नियमकल्पनम् अरुणोदयवेलायां स्नायाक्षौचं विधाय च सन्ध्यातर्पणकार्यञ्च नित्यं संक्षेपतश्चरेत् कथाश्रवणयोग्यत्वसिद्धये गाश्चदापयेत् समस्तविघ्नहर्तार माधव गणपतिं यजेत कलशास्यापि संस्थाप्य पूजयेत् तत्र दिग्भवान् वटुकं क्षेत्रपालं च योगिनीर्मातृकास्तथा तुलसीं चापि सम्पूज्य गृहान् शृणुश्च शङ्करम् नवाक्षरेण मनुना पूज्येत् जगदम्बिकां सर्वोपचारैः सम्पूज्य श्रीभागवतपुस्तकं श्रीदेव्याभाङ्गमयीं मूर्तिं यथा वक्षोभनाक्षरं कथा विघ्नोपशान्त्यर्थं वृणुयात्त पञ्चवाडभान् जाप्योर्णवर्णमन्त्रस्तैः पाठ्याः सप्तशतस्तवः प्रदक्षिणनमस्कारान् कृत्वान्ते स्तुतिमाचर्येत् कात्यायनी महामाये भवानी भुवनेश्वरी संसारसागरे मगनं मामुद्धर कृपामये ब्रह्म विष्णु शिवाराध्ये प्रसीद जगदम्बिके मनोभिलसितं देवी वरं देहि नमोऽस्तु ते इति सम्प्रार्थ्य शृणुयात् कथामनियतमानसः वक्तारञ्चापि सम्पूज्य व्यासबुद्ध्या यतात्मवान् माल्यालङ्कारवस्त्राद्यैः सम्भूष्य प्रार्थयेच्च तं सर्वशास्त्रेतिहासज्ञ व्यासरूप नमोऽस्तु ते कथा चन्द्रोदयेनान्तस्तमः स्तोमं निराकुरु तदग्रे तु नवान्तं कर्तव्यनियमस्तथा विप्राधीनोपवेश्यादौ सम्पूज्योपविश्येत् स्वयं श्रोतव्यं सावधानेन चतुर्वर्गफलाप्तये गृहपुत्र कलत्राप्त धनचिन्तामपास्य च सूर्योदयं समारभ्य किञ्चित् सूर्येऽवशेषिते मुहूर्तमात्रं विश्रम्य मध्याह्ने वाचयेत् सुधिः मलमूत्रजयायैषां लघुभोजनं ह्यस्यते हविष्यानं वरं भोज्यं सकृदेव कथार्थिना अथवा स्यात् फलाहारी पयोभुगवा व्रतासनः यथा स्यान कथा विघ्न अस्तथा कार्यं विचक्षणैः कथाश्रवणनिष्ठानां वक्ष्यामि नियमं द्वजाः ब्रह्म विष्णुर्महेशानां मध्ये ये भेददर्शिनः देवी भक्तिविहीनायै पाखण्डा हिंसकाः खलाः विप्रद्रुहो नास्तिकायै नहति योग्याः कथाश्रवे ब्रह्मस्वहरणीयलुब्धाः परदारध्यनेषु च देवस्वहरणेत्येषां
नाधिकाराः कथास्रवी ब्रह्मचारी च भूसायी सत्यभक्ता जितेन्द्रियः कथासमाप्तौ भुञ्जीत पत्रावल्यन्यतात्मवान् वृन्ताकञ्च कलिन्दञ्च तैलञ्च दुदलं मधु दग्धमन्नं पर्युषितं भावदुष्टं त्यजेत व्रती आमिषञ्चामसूरान्न मुदक्यादृष्टमिव च रसोनं मूलकं हिङ्गुं पलाण्डुं गृञ्जनं तथा कूष्माण्डं नलिकाशाकं भुञ्जीत कथाव्रती कामं क्रोधं मदं लोभं दम्भं मानं च वर्जयेत् विप्र दृक्पतित व्रात्य स्वपाक यवनान्त्यजैः उदक्यया वेद बाह्येर्न होवदिद्याः कथाव्रती वेद गुरु विप्राणां स्त्रीराज्ञं महतां तथा देवानां देवभक्तानां न निन्दां शृणुयादपि विनयं चार्जवं शौचं दयां चामितभाषणम् उदारं मानसञ्चैव कुर्याद्यस्तु कथाव्रती शिवत्रे कुष्ठे क्षयीरुग्णो भाग्यहीनश्च पापकृत् दरिद्रश्चानापत्यस्य भक्त्या मामा शृणुयात् कथां वन्ध्या वा काकवन्ध्या वा दुर्भगा वा मृतार्भका पतद गर्भाङ्गनाय च ताभिः श्राव्या तथा कथा धर्मार्थकाममोक्षांश्च यो वाङ्क्षति विना श्रमम् भगवत्या भागवतं श्रोतव्यं तेन जतनतः कथादिनानि चैतानि नवयज्ञैः समानि तेषु दत्तं हुतं जप्त मनन्तफलदं भवेत् एवं व्रतं न वाहन्तु कृत्वोद्यापनमाचरेत् महाष्टमी व्रतं यद्वत्तथा कार्यं फलेप्सुभिः निष्कामाः श्रवणेनैव पूता मुक्तं व्रजन्ति भोगमोक्षप्रदां नृणां यथा भगवती परा पुस्तकस्य च वक्तुष्य पूजाकार्या तु नित्यशः वक्त्रा दत्तं प्रसादं तु गृहेण याद भक्तिपूर्वकं कुमारीः पूजये नित्यं भोजयेत प्रार्थयेच्च सुवासिनीश्च विप्रांस तस्या सिद्धिर्न संशयः गायत्र्या नाम सहस्रं समाप्तावथ वा पठेत् विष्णोर्नाम सहस्रञ्च सर्वदोषोपशान्तये यस्य स्मृत्या च नामोक्त्या तपो यज्ञक्रियादिषु न्यूनं सम्पूर्णतां याति तस्माद् विष्णोञ्च कीर्तयेत् देव्याः सप्तशती मन्त्रैः समाप्तौ होममाचरेत् देवी माहात्म्यमूलेन नवार्णमनुनाथवा गायत्र्या त्वथवा भूमः पायसेन ससर्पिष यतो भागवतं ते तद् गायत्रीमयमिहृतं वाचकं तोषयेत् सम्यग् वस्त्र भूषधनादिभिः प्रसन्ने वाचके सर्वाः प्रसन्नास्तस्य देवताः ब्राह्मणान् भोजयेत् भक्त्या दक्षिणाभिश्च तोषयेत् पृथिव्यं देवरूपास्ते तुष्टे स्वीप्सितं फलं सुवासिनीः कुमारीश्च देवी भक्त्या च भोजयेत् ताभ्योऽपि दक्षिणां दत्त्वा प्रार्थयेत् सिद्धिमात्मनः दद्याद्दानानि चान्यानि सुवर्णं गाः पयस्विनिः हयान्निभान्मेदिनीञ्च
तस्य स्यादक्षयं फलम्। देवी भागवतं चेतल्लिखितं शोभनाक्षरम् हेमसिंहासने स्थाप्य पट्टवस्त्रेण वेष्टितम्। अष्टम्यां नवम्याञ्च वाचिकायार्चितायुच दद्यात् स भोगान् भुक्त्वेह दुर्लभं मोक्षमाप्नुयात्। दरिद्रो दुर्बलो बालस्तरुणो जरठोऽपि वा पुराणवेत्या वन्द्यः स्यात् पूज्यो मान्यस्तु सर्वदा। सन्ति लोकस्य बहवो गुरवो गुणजनमतः सर्वेषामपि तेषाञ्च पुराणज्ञः परो गुरुः पौराणिको ब्राह्मणस्तु व्यासासनसमास्मृतः। आसमाप्ते प्रसङ्गे तु नमस्कुर्यान्न कस्यचित् पौराणिकीं कथं दिव्यां येऽपि शृण्वन्त्यः भक्तितः तेषां पुण्यफलं नास्ति दुःखदारिद्र्यभागिनम्। असम्पूज्य पुराणं तु ताम्बूलकुसुमादिभिः ये शृण्वन्ति कथां देव्यास्ते दरिद्रा भवन्ति। कीर्त्यमानां कथां त्यक्त्वा ये व्रजन्त्यन्यतो नराः भोगान्तरे प्रणश्यन्ति तेषां दारास्य सम्प्रदः। ये च तुङ्गासनारूढाः कथां शृण्वन्ति दाम्भिकाः ते वायसा भवन्त्यत्र भुक्त्वा निरययातनां। ये चाढ्यासनसंस्थांश्च ये वीरासनसंस्थिताः शृण्वन्ति च कथां दिव्यां ते सुरर्जुनसाखिनः। कथायां कीर्त्यमानायां ये वदन्ते दुरोत्तरं रासभास्ते भवन्ति प्रकलासास्ततः परं निन्दन्ति ये पुराणज्ञान् कथां वा पापहरिणीं। ते तु जन्मशतां दृष्टाः शुनकाः शूर्णसंशयः ये शृण्वन्ति कथां वक्तुः समानासनसंस्थिताः गुरुतल्पसमं पापं लभन्ते नरकालयाः। ये च प्रणम्य शृण्वन्ति ते भवन्ति विसद्रुमाः शयाना येऽपि शृण्वन्ति भवन्त्यजगराहयः। ये कदाचन पौराणिं न शृण्वन्ति कथां नराः ते घोरं नरकं भुक्त्वा भवन्ति वनसूकराः। ये कथां नानुमोदन्ति विघ्नं कुर्वन्ति ये शठाः कोट्याब्धं निरयं भुक्त्वा भवन्ति ग्रामसूकराः। आसनं भाजनं द्रव्यं फलं वस्त्राणि कम्बलं पुराणज्ञाय यक्ष्यन्ति ते व्रजन्ति हरेः पदम्। पुराणपुस्तकस्यापि ये पट्टवसनं नवं प्रयक्षन्ते शुभं सूत्रं ते नराः सुखभागिनः। पुराणानां तु सर्वेषां श्रवणाद्यतफलं लभेत् तस्माच्छतगुणं पुण्यं देवी भागवता लभ्येत्। यथा सरित्सो प्रवरा गङ्गा देवेषु शङ्करः काव्ये रामायणं यद्ज्योति समत्सु यथा रविः आह्लादकानां चन्द्रस्य धनानां च यथा यशः क्षमावतं यथा भूमिर्गाम्भीर्ये सागरो यथा मन्त्राणां चैव सावित्री पापनाशे हरस्मृतिः। अष्टादश पुराणानां देवी भागवतं तथा येन केनाप्युपायेन नवक्रत्वः शृणोतु चेत् न शक्यं तत् फलं
वक्तुं जीवनमुक्तः स एव हि राजशत्रो भये प्राप्ये महामारी भये तथा दुर्भिक्षे राष्ट्रभङ्गे च तक्षान्त्ये शृणुयादिदं भूतप्रेतविनाशाय राज्यलाभाय शत्रुतः पुत्रलाभाय शृणुयाद्देवी भागवतं द्वजाः श्रीमद्भागवतं यस्तु पठेद्वा शृणुयादपि श्लोकार्धं श्लोकपादं वा स याति परमां गतिम् भगवत्या स्वयं दिव्या श्लोकार्धेन प्रकाशितं शिष्या प्रशिष्यद्वारेण तदेवा विपुले व्रतं न गायत्र्याः परो धर्मो न गायत्र्याः परं तपः न गायत्र्याः समो देवो न गायत्र्याः परो मनुः गातारं त्रायते यस्मात् गायत्री तेन सूच्यते सात्र भागवते देवी सरहस्या प्रतिष्ठिता अतो भागवतस्यास्य देव्याः प्रीतिकरस्य च महान्त्यपि पुराणानि कलां नरन्ति षोडशी श्रीमद्भागवतं पुराणममलं यद् ब्रह्मणानां धनं धर्मो धर्मश्रुतेन यत्र गदितो नारायणेनामलः गायत्र्यास्य रहस्यमत्र चामणिद्वीपस्य संवर्णितः श्रीदेव्या हिमभूभृते भगवती गीता च गीता स्वयं तस्मान्नास्य पुराणस्य लोकेऽन्यतसदृशं परम् अतः सदैव संसेव्यं देवी भागवतं ध्वजः यस्याः प्रभावमखिलं न हि वेदधाता नो वा हरेर्न गिरिशो न हि चाप्यनन्तः अंसांसका अपि च ते किमुतान्यदेवा स्तहस्यै नमोऽस्तु सततं जगदम्बिकायै स्तस्यै नमोऽस्तु सततं जगदम्बिकायै यातपादपङ्कजरजः समवाप्य विश्वं ब्रह्मा सृजत्यनुदिनं च बिभर्ति विष्णुः रुद्रस्य संहरति नेत्रथा समरथा स्तस्यै नमोऽस्तु सततं जगदम्बिकायै स्तस्यै नमोऽस्तु सततं जगदम्बिकायै शुधाकूपारान्तस्त्री दशतरुवाटिविलसिते मणिद्वीपे चिन्तामणिमयव्रहे चित्ररुचिरे विराजन्ती मम्बां परिशिवहृदि स्मेरवदनां नरो ध्यात्वा भोगं भजति खलु मोक्षं च लभते ब्रह्मेशाच्युत सक्रमाद्यैर्महर्षिभिरुपासिता जगतां श्रेयसे सास्तु मणिद्वीपाधिदेवता
अथ श्री सत्यकामः श्रीस्कन्दपुराणे मानसखण्डे श्रीमद्देवी भागवत महात्म्ये देवी भागवत श्रवण विधिवर्णनम्। अथ श्रीपञ्चमः